अनात्मवासनाजालैः स्थिरो भूतात्मवासना नित्यात्मनिष्ठया तेषां नाशे भाति स्वयं स्फुटा। यथा यथा प्रत्यगवस्थितं मनः तथा तथा मुञ्चति बाह्यवासना। निःशेषमोक्षे सति वासनानामात्मानुभूतिः प्रतिबन्धशून्या। स्वात्मन्येव सदा स्थित्या मनो नश्यति योगिनः वासनानां क्षयश्चातः स्वाध्यासापनयं कुरु। तमोद्वाभ्यां रजः सत्त्वात् सत्त्वं शुद्धेन नश्यति तस्मात् सत्त्वमवष्टभ्य स्वाध्यासापनयं कुरु। प्रारब्धं पुष्यति वपुरिति निश्चित्य निश्चलः धैर्यमालम्ब्य यत्नेन स्वाध्यासापनयं कुरु। नाहं जीवः परं ब्रह्मेत्यतद्वृत्त्या नाहं जीवः परं ब्रह्मेत्यतद्व्यावृत्तिपूर्वकं वासनावेगतः प्राप्तः स्वाध्यासापनयं कुरु। श्रुत्या युक्त्या स्वानुभूत्या ज्ञात्वा सार्वत्म्यमात्मनः क्वचिदाभासतः प्राप्त स्वाध्यासापनयं कुरु। अन्नदानविसर्गाभ्यामीशन्नास्ति क्रिया मुनेः तदेकनिष्ठया नित्यं स्वाध्यासापनयं कुरु। तत्त्वमस्यादिवाक्योऽथ ब्रह्मात्मैकत्वबोधतः ब्रह्मण्यात्मत्वदार्ढ्याय स्वाध्यासापनयं कुरु। अहं भावस्य देहेऽस्मिन् निःशेषविलयावधि सावधानेन युक्तात्मा स्वाध्यासापनयं कुरु। प्रतीतिर्जीवजगतोः स्वप्नवद्भाति यावता तावन्निरन्तरं विद्वन् स्वाध्यासापनयं कुरु। निद्रायालोकवार्तायाः शब्दादेरपि विस्मृतेः क्वचिन्नावसरं दत्त्वा चिन्तयात्मानमात्मनि। मातापित्रोर्मलोद्भूतं मलमांसमयं वपुः त्यक्त्वा चाण्डालवद्दूरं ब्रह्मीभूय कृती भव। घटाकाशं महाकाश इवात्मानं परात्मनि विलाप्याखण्डभावेन तूष्णीं भव सदा मुने। स्वप्रकाशमधिष्ठानं स्वयंभूय सदात्मना ब्रह्माण्डमपि पिण्डाण्डं त्यज्यतां मलभाण्डवत्। चिदात्मनि सदानन्दे देहारूढामहं धियं निवेश्य लिङ्गमुत्सृज्य केवलो भव सर्वदा। यत्रैष जगदाभासो दर्पणान्तः पुरं यथा तद्ब्रह्माहमिति ज्ञात्वा कृतकृत्यो भविष्यसि। यत्सत्यभूतं निजरूपमाद्यं चिदद्वयानन्दमरूपमक्रियं
तदेत्यमिथ्या वपुरुत्सृजयित शैलूषवद्वेषमुपात्तमात्मनः सर्वात्मना दृश्यमिदं मृषैव नैवाहमर्थः क्षणिकत्वदर्शनात् जानाम्यहं सर्वमिति प्रतीतिः कुतोऽहमादेः क्षणिकस्य सिद्ध्येत् अहं पदार्थस्त्वहमादिसाक्षी नित्यं सुषुप्तावपि भावदर्शनात् ब्रूते ह्यजो नित्य इति श्रुतिस्वयं तत्प्रत्यगात्मा सदसद्विलक्षणः विकारिणां सर्वविकारवेत्ता नित्यो विकारो भवितुं समर्हति मनोरथस्वप्नसुषुप्तिषु स्फुटं पुनः पुनर्दृष्टमसत्त्वमेतयोः अतोऽभिमानं त्यजमांसपिण्डे पिण्डाभिमानिन्यपि बुद्धिकल्पिते कालत्रयावाद्यमखण्डबोधं ज्ञात्वा स्वमात्मानमुपैहि शान्तिम् त्यजाभिमानं कुलगोत्रनाम रूपाश्रमेष्वार्दशवाश्रितेषु लिङ्गस्य धर्मानपि कर्तृतादीन्स्त्यक्त्वा भवाखण्ड सुखस्वरूपः त्यजाभिमानं कुलगोत्रनाम रूपाश्रमेष्वार्दशवाश्रितेषु लिङ्गस्य धर्मानपि कर्तृतादीन्स्त्यक्त्वा भवाखण्डसुखस्वरूपः सन्त्यन्ये प्रतिबन्धाः पुंसः संसारहेतवो दृष्टाः तेषामेषां मूलं प्रथमविकारो भवत्यहङ्कारः यावत् स्यात् स्वस्य सम्बन्धो हङ्कारेण दुरात्मना तावन्न लेशमात्रापि मुक्तिवार्ता विलक्षणा अहङ्कारग्रहान्मुक्तः स्वरूपमुपपद्यते चन्द्रवद्विमलः पूर्णः सदानन्दः स्वयं प्रभः यो वा पुरैषोऽहमिति प्रतीतो बुद्ध्या विक्लिप्तस्तमसातिमूढया तस्यैव निःशेषतया विनाशे ब्रह्मात्मभावः प्रतिबन्धशून्यः ब्रह्मानन्दनिधिर्महाबलवता हङ्कारघोराहिना संवेष्ट्यात्मनि रक्ष्यते गुणमयैश्चण्डैस्त्रिभिर्मस्तकैः विज्ञानाख्यमहासिनाद्युतिमता विच्छिद्य शीर्षत्रयम् निर्मूल्याहिमिमं निधिं सुखकरं धीरोऽनुभोक्तुं क्षमः यावद्वा यत्किञ्चित् विषदोषस्फूर्तिरस्ति चेद्देहे कथमारोग्याय भवेत् तद्वदहं तापि योगिनो मुक्त्यै
अहमोऽत्यन्तनिवृत्त्या तत्कृतनानाविकल्पसंहृत्या प्रत्यक्तत्वविवेकादयमहमस्मीति विन्दते तत्त्वम्। अहं कर्तृर्यस्मिन्नहमिति मतिं मुञ्च सहसा विकारात्मन्यात्म प्रतिफलजुषि स्वस्थितिमुषि यदध्यासात् प्राप्ता जनिमृति जरा दुःखबहुलाः प्रतीचश्चिन्मूर्ते स्तव सुखतनोः संश्रितिरियम्। सदैकरूपस्य चिदात्मनो विभो रानन्दमूर्तेरनवद्यकीर्तेः नैवान्यथा क्वाप्यविकारिणस्ते विनाहमध्यासममुष्य संश्रितिः। तस्मादहङ्कारमिमं स्वशत्रुं भोक्तुर्गले कण्टकवत् प्रतीतम् विच्छिद्य विज्ञानमहासिना स्फुटम् भुङ्क्ष्वात्मसाम्राज्यसुखं यथेष्टम्। ततोऽहमादेर्विनिवृत्य वृत्तिम् सन्त्यक्तरागः परमार्थलाभात् तूष्णीं समास्वात्मसुखानुभूत्या पूर्णात्मना ब्रह्मणि निर्विकल्पः। समूलकृतोऽपि महानहं पुनर्व्युल्लेखितः स्याद्यदि चेतसा क्षणम् सञ्जीव्य विक्षेपशतं करोति नभस्वता प्रावृषि बारिदो यथा। निगृह्य शत्रो रहमोऽवकाशः क्वचिन्न देयो विषयानुचिन्तया स एव सञ्जीवनहेतुरस्य प्रक्षेणजम्बीरतरोरिवाम्बु। देहात्मना संस्थित एव कामी विलक्षणः कामयिता कथं स्यात् अतोऽर्थसन्धानपरत्वमेव वेदप्रसक्त्या भवबन्धहेतुः। कार्यप्रवर्धनाद्बीज प्रवृद्धिः परिदृश्यते कार्यनाशाद्बीजनाश तस्मात् कार्यं निरोधयेत्। वासनावृद्धितः कार्यं कार्यवृद्ध्या च वासना वर्धते सर्वथा पुंसः संसारो न निवर्तते। संसारबन्धविच्छित्यै तद्वयं प्रदहेद्यदि संसारबन्धविच्छित्यै तद्वयं प्रदहेद्यतिः। वासनावृद्धिरेताभ्यां चिन्तया क्रियया बहिः ताभ्यां प्रवर्धमाना सा सूते संश्रितिमात्मनः त्रयाणां च क्षयोपायः सर्वावस्थासु सर्वदा। सर्वत्र सर्वतः सर्वं ब्रह्ममात्रावलोकनं सद्भाववासनादार्ढ्यात् तत्त्रयं लयमश्नुते। क्रियानाशे भवेत् चिन्ता
नाशोऽस्माद्वासनाक्षयः वासनाप्रक्षयो मोक्षः सो जीवन्मुक्तिरिष्यते सद्वासना स्फूर्तिविजृम्भणे सति यसौ विलीनात्वहमादिवासना अतिप्रकृष्टाप्यरुणप्रभायां विलीयते साधु यथा तमिश्रा तमस्तमः कार्यमनर्थजालं न दृश्यते सत्युदिते दिनेशे तथा द्वयानन्दरसानुभूतौ नैवास्ति बन्धो न च दुःखगन्धः दृश्यं प्रतीतं प्रविलापयन् स्वयं सन्मात्रमानन्दघनं विभावयन् समाहितः सन् बहिरन्तरं वा कालं नयेथाः सति कर्मबन्धे प्रमादो ब्रह्मनिष्ठायां न कर्तव्यः कदाचन प्रमादो मृत्युरित्याह भगवान् ब्रह्मणः सुतः न प्रमादादनर्थोऽन्यो ज्ञानिनः स्वस्वरूपतः तमो मोहस्ततोऽहंधि स्ततो बन्धस्ततो व्यथा विषयाभिमुखं दृष्ट्वा विद्वांसमपि विस्मृतिः विक्षेपयति धीदोषैर्योषाजारमिव प्रियम् यथा प्रकृष्टं शैवालं क्षणमात्रं न तिष्ठति आवृणोति तथा माया प्राज्ञं वापि पराङ्मुखम् लक्ष्यच्युतं चेद्यदि चित्तमीषत् बहिर्मुखः सन्निपतेस्ततस्ततः प्रमादतः प्रच्युतकेलिकन्दुकः सोपानपङ्क्तौ पतितो यथा तथा विषयेष्वाभिषच्चेतः सङ्कल्पयति तद्गुणान् सम्यक् सङ्कल्पनात् कामः कामात् पुंसः प्रवर्तनम् ततः स्वरूपविभ्रंशो बिभ्रष्टस्तु पतत्यधः पतितस्य विना नाशं पुनर्नारोह ईक्ष्यते संकल्पं वर्जयेत्तस्मात् सर्वानर्थस्य कारणम् अतः प्रमादान्न परोऽस्ति मृत्युर्विवेकिनो ब्रह्मविदः समाधौ समाहितः सिद्धिमुपैति सम्यक् समाहितात्मा भव सावधानः जीवतो यस्य कैवल्यं विदेहे च स केवलः यत्किञ्चित् पश्यतो भेदं भयं ब्रूते यजुश्रुतिः यदा कदा वापि विपश्चिदेष ब्रह्मण्यनन्तेऽप्यणुमात्रभेदं पश्यत्यथा मुष्य भयं तदेव यदीक्षितं भिन्नतया प्रमादात् श्रुतिस्मृति न्यायशतैर्निषिद्धे दृश्ये त्रयः स्वात्ममतिं करोति उपैति दुःखोपरि दुःखजातं निषिद्धकर्ता समलिम्लुचो यथा सत्याभिसन्धानरतो विमुक्तो महत्त्वमात्मीयमुपैति नित्यम्
मिथ्याभिसन्धानरतस्तु नश्येत् दृष्टं तदेतत् यच चोरचोरयोः सत्याभिसन्धानरतो विमुक्तो महत्त्वमात्मीयमुपैति नित्यम् मिथ्याभिसन्धानरतस्तु नश्येत् दृष्टं तदेतद् यदचोरचोरयोः यतिरसदनुसन्धिं बन्धहेतुं विहाय स्वयमयमहमस्मीत्यात्मदृष्ट्यैव तिष्ठेत् सुखयति ननु निष्ठा ब्रह्मणि स्वानुभूत्या हरति परमविद्यां कार्यदुःखं प्रतीतम् बाह्यानुसन्धिः परिवर्धयेत् फलम् दुर्वासनामेव ततस्ततोऽधिकाम् ज्ञात्वा विवेकैः परिहृत्य बाह्यं स्वात्मानुसन्धिं विदधीत नित्यम् बाह्ये निरुद्धे मनसः प्रसन्नता मनः प्रसादे परमात्मदर्शनम् तस्मिन् सुदृष्टे भवबन्धनाशो बहिर्निरोधः पदवी विमुक्तेः कः पण्डितः सन्सदसद्विवेकी श्रुतिप्रमाणः परमार्थदर्शी जानन्हि कुर्यादसतोऽवलम्बं स्वपातहेतोः शिशुवन्मुमुक्षुः देहादिसंसक्तिमतो न मुक्तिर्मुक्तस्य देहाद्यभिमत्यभावः सुप्तस्य नो जागरणं न जाग्रतः स्वप्नस्तयोर्भिन्नगुणाश्रयत्वात् अन्तर्बहि स्वं स्थिरजङ्गमेषु ज्ञानात्मना धारतया विलोक्य त्यक्ताखिलोपाधिरखण्डरूपः पूर्णात्मना यः स्थित एष मुक्तः सर्वात्मना बन्धविमुक्तिहेतुः सर्वात्मभावान्न परोऽस्ति कश्चित् दृश्याग्रहे सत्यमुपद्यतेऽसौ सर्वात्मभावोऽस्य सदात्मनिष्ठया दृश्यस्याग्रहणं कथं नु घटते देहात्मना तिष्ठतो बाह्यार्थानुभवप्रसक्तमनसस्तत्तत्क्रियां कुर्वतः सन्न्यस्ताखिलधर्मकर्मविषयैर्नित्यात्मनिष्ठापरैस्तत्त्वज्ञैः करणीयमात्मनि सदानन्देच्छुभिः यत्नतः सार्वात्म्यसिद्धये भिक्षोः कृतश्रवणकर्मणः समाधिं विदधात्येषा शान्तो दान्त इति श्रुतिः आरूढशक्तेरहमो विनाशः कर्तुं न शक्यः सहसापि पण्डितैः ये निर्विकल्पाख्यसमाधिनिश्चला स्थानन्तरानन्तभवा हि वासनाः अहं बुद्ध्यैव मोहिन्या योजयित्वा वृतेर्बलात् विक्षेपशक्तिः पुरुषं विक्षेपयति तद्गुणैः
विक्षेपशक्तिविजयो विषमो विधातु निःशेषमावरणशक्तिनिवृत्त्यभावे दृग्दृश्ययोः स्फुटपयो जलवद्विभागे नश्येत्तदावरणमात्मनि च स्वभावात् निःसंशयेन भवति प्रतिबन्धशून्यो निक्षेपणं नहि तदा यदि चेन्मृषार्थे सम्यग् विवेकः स्फुटबोधजन्यो विभज्य दृग्दृश्यपदार्थतत्त्वं छिनत्ति मायाकृतमोहबन्धं यस्माद्विमुक्तस्य पुनर्न संश्रुतिः परावरैकत्वविवेकबह्निर्दहत्यविद्यागहनं ह्यशेषं किं स्यात् पुनः संसरणस्य बीजमद्वैतभावं समुपेयुषोष्य आवरणस्य निवृत्तिर्भवति च सम्यक् पदार्थदर्शनतः मिथ्याज्ञानविनाशस्तद्वद् विक्षेपजनितदुःखनिवृत्तिः एतत्तृतीयं दृष्टं सम्यग् रज्जुस्वरूपविज्ञानात् तस्माद् वस्तु सतत्वं ज्ञातव्यं बन्धमुक्तये विदुषा अयोग्नियोगादिव सत्समन्वयान् मात्रादिरूपेण विजृम्भते धीः तत्कार्यमेतत्तृतीयं यतो मृषा दृष्टं भ्रमस्वप्नमनोरथेषु ततो विकाराः प्रकृतेरहम्मुखा देहावसाना विषयाश्च सर्वे क्षणेऽन्यथा भाविनि एष आत्मा नोदेति नाप्येति कदापि नान्यथा नित्याद्वयाखण्डचिदेकरूपो बुद्ध्यादिसाक्षी सदसद्विलक्षणः अहं पदः प्रत्ययलक्षितार्थः प्रत्यक् सदानन्दघनः परात्मा इत्थं विपश्चित् सदसद्विभज्य निश्चित्य तत्त्वं निजबोधदृष्ट्या इत्थं विपश्चित् सदसद्विभज्य निश्चित्य तत्त्वं निजबोधदृष्ट्या ज्ञात्वा स्वमात्मानमखण्डबोधं तेभ्यो विमुक्तः स्वयमेव शाम्यति अज्ञानहृदयग्रन्थैर्निःशेषविलयस्तदा समाधिना विकल्पेन यदाद्वैतात्मदर्शनम् त्वमहमिदमितीयं कल्पना बुद्धिदोषात् प्रभवति परमात्मन्यद्वये निर्विशेषे प्रविलसति समाधावस्य सर्वो विकल्पो विलयनमुपगच्छेत् वस्तुतत्त्वावधृत्या शान्तोदान्तः परमुपरतः क्षान्तियुक्तः समाधिं कुर्वन्नित्यं कलयति यतिः स्वस्य सर्वात्मभावम्
तेनाविद्यातिमिरजनितान् साधु दग्ध्वा विकल्पान् ब्रह्माकृत्या निवसति सुखम् निष्क्रियो निर्विकल्पः। समाहिता ये प्रविलाप्य बाह्यम् श्रोत्रादिचेतः स्वमहं चिदात्मनि तैव मुक्ता भवपाशबन्धैर्नान्ये तु पारोक्ष्यकथा विधायिनः। उपाधिभेदात् स्वयमेव भिद्यते चोपाध्यपोहे स्वयमेव केवलः तस्मादुपाधेर्विलयाय विद्वान् वसेत् सदा कल्पसमाधिनिष्ठया। सति सक्तो नरो याति सद्भावं ह्येकनिष्ठया कीटको भ्रमरं ध्यायन् भ्रमरत्वाय कल्पते। क्रियान्तरासक्तिमपास्य कीटको ध्यायन् यथालिं यलिवावमृच्छति तथैव योगी परमात्मतत्त्वं ध्यात्वा समायाति तदेकनिष्ठया। अतीव सूक्ष्मं परमात्मतत्त्वं न स्थूलदृष्ट्या प्रतिपत्तुमर्हति समाधिनात्यन्तसुसूक्ष्मवृत्त्या ज्ञातव्यमार्यैरतिशुद्धबुद्धिभिः। यथा सुवर्णौ पुटपाकशोधितं त्यक्त्वा मलं स्वात्मगुणं समृच्छति तथा मनः सत्त्वरजस्तमो मलं ध्यानेन संत्यज्य समेति तत्त्वं ध्यानेन संत्यज्य समेति तत्त्वं। निरन्तराभ्यासवशात् तदित्थं पक्वं मनो ब्रह्मणि लीयते यदा तदा समाधिः सविकल्पवर्जितः स्वतोऽद्वयानन्दरसानुभावकः। समाधिनानेन समस्तवासना ग्रन्थैर्विनाशोऽखिलकर्मनाशः अन्तर्बहिः सर्वत एव सर्वदा स्वरूपविस्फूर्तिरयत्नतः स्यात्। श्रुतेः शतगुणं विद्यान् मननं मननादपि निदिध्यासं लक्षगुण मनन्तं निर्विकल्पकम्। निर्विकल्पकसमाधिना स्फुटं ब्रह्मतत्त्वमवगम्यते ध्रुवं नान्यथा चलतया मनोगतेः प्रत्ययान्तरविमिश्रितं भवेत्। अतः समाधत्स्व यतेन्द्रियः सदा निरन्तरं शान्तमनाः प्रतीचिः। विध्वंसयध्वान्तमनाद्य विद्यया कृतं सदेकत्वविलोकनेन। अतः समाधत्स्व यतेन्द्रियः सदा निरन्तरं शान्तमनाः प्रतीचि। विध्वंसयध्वान्तमनाद्य विद्यया कृतं सदेकत्वविलोकनेन। योगस्य प्रथमं द्वारं वाङ्निरोधोपरिग्रहः
निराशा च निरीहा च नित्यमेकान्तशीलता एकान्तस्थितिरिन्द्रियो परमणे हेतुर्दमश्चेतसः संरोधे करणं शमेन विलयं यायादहं वासना तेनानन्दरसानुभूतिरचला ब्राह्मी सदा योगिनः तस्माच्चित्तनिरोध एव सततं कार्यः प्रयत्नान्मुनेः वाचं नियच्छात्मनि तं नियच्छ बुद्धौ धियं यच्छ च बुद्धिसाक्षिणि तं चापि पूर्णात्मनि निर्विकल्पे विलाप्य शान्तिं परमां भजस्व देहप्राणेन्द्रियमनो बुद्ध्यादिभिरुपाधिभिः यैर्यैर्वृत्तेः समायोग तत्तद्भावोऽस्य योगिनः तन्निवृत्त्या मुनेः सम्यक् सर्वोपरमणं सुखं सन्दृश्यते सदानन्द रसानुभव विप्लवः अन्तस्त्यागो बहिस्त्यागो विरक्तस्यैव युज्यते त्यजत्यन्तर्बहिस्सङ्गं विरक्तस्तु मुमुक्षया बहिस्तु विषयैः सङ्गस्तथान्तरहमादिभिः विरक्त एव शक्नोति त्यक्तुं ब्रह्मणि निष्ठितः वैराग्यबोधौ पुरुषस्य पक्षिवत् पक्षौ विजानीहि विचक्षणत्वं विमुक्तिसौधाग्रतलाधिरोहणं ताभ्यां विना नान्यतरेण सिद्ध्यति अत्यन्तवैराग्यवतः समाधिः समाहितस्यैव दृढः प्रबोधः प्रबुद्धतत्त्वस्य हि बन्धमुक्तिर्मुक्तात्मनो नित्यसुखानुभूति वैराग्यस्य परं सुखस्य जनकं पश्यामि पश्यात्मना तच्चेच्छुद्धतरात्मबोधसहितं स्वाराज्यसाम्राज्यधुक् एतद्वारमजश्रमुक्तियुवतेर्यस्मात् त्वमस्मात् परं सर्वत्रास्पृहया सदात्मनि सदा प्रज्ञां कुरु श्रेयसे आशां छिन्धि विशोपमेषु विषयेष्वेषैव मृत्योः श्रुतिस्त्यक्त्वा जातिकुलाश्रमेष्वभिमतिं मुञ्चाति दूरात् क्रियाः देहादावसति त्यजामधिषणां प्रज्ञां कुरुष्वात्मनि त्वं दृष्टास्यमलोऽसि निर्द्वयपरं ब्रह्मासि यद्वस्तुतः लक्ष्ये ब्रह्मणि मानसं दृढतरं संस्थाप्य बाह्येन्द्रियं स्वस्थाने विनिवेश्य निश्चलतनुश्चोपेक्ष्य देहस्थितिम् ब्रह्मात्मैक्यमुपेत्य तन्मयतया चाखण्डवृत्त्या निशम् ब्रह्मानन्दरसं पिबात्मनि मुदा शून्यैः किमन्यैर्भ्रमैः अनात्मचिन्तनं त्यक्त्वा कश्मलं दुःखकारणं चिन्तयात्मानमानन्दरूपं यन्मुक्तिकारणम् एष स्वयं ज्योतिरशेषसाक्षी
विज्ञानकोशे विलसत्यजस्रम् लक्ष्यं विधायैनमसद्विलक्षणा मखण्डवृत्त्यात्मतयानुभावय एतमच्छिन्नया वृत्त्या प्रत्ययान्तरशून्यया उल्लेखयन् विजानीयात् स्वस्वरूपतया स्फुटम् अत्रात्मत्वं दृढीकुर्वन् नहमादिषु सन्त्यजन् उदासीनतया तेषु तिष्ठेद्घटपटादिवत् विशुद्धमन्तःकरणं स्वरूपे निवेश्य साक्षण्यवबोधमात्रे शनैर्निश्चलतामुपानयन् पूर्णत्वमेवानु विलोकयेत्ततः।